श्रीगुरुभ्यो नमः। हरिः ॐ। समिष्टयजोगुंषि जुहोति समिष्टयजोगुंषीति समिष्टयजोगुंषि जुहोति यज्ञस्य समिष्ट्यै समिष्ट्यै यत् समिष्ट्या इति समिष्ट्यै यद्वै यज्ञस्य क्रूरं यत् यद्विलिष्टं यत् विलिष्टमिति विलिष्टं यदत्येति यत् अत्येतीत्यतीयेति यन्न नात्येति यत् अत्येतीत्यतीयेति यदधिकरोति यत् अधिकरोतीत्यधिकरोति यन्न नापि अपि करोति तद् तदेव तैः प्रीणाति नव जुहोति नव वै पुरुषे प्राणाः पुरुषेण प्राणानि प्राणाः पुरुषेण यज्ञः संमितो यावान् संमित इति संमितः यावानेव यज्ञस्तं तं प्रीणाति षड्ग्मिजानि जुहोति षड्वै ऋतवः ऋतूनेव प्रीणाति त्रीणि यजोगुंषि त्रय इमे लोका इमानेव लोकान् प्रीणाति यज्ञं गच्छ यज्ञपतिं गच्छ यज्ञपतिमिति यज्ञपतिं गच्छेति इत्याह यज्ञपतिमेव यज्ञपतिमिति यज्ञपतिम् एनं गमयति स्वां योनिं गच्छेति इत्याह स्वामेव एनं योनिं गमयत्येषः एष ते यज्ञो यज्ञपते सह सूक्तवाकः यज्ञपद इति यज्ञपतेः सह सूक्तवाकः सुवीरः सह सूक्तवाक इति सह सूक्तवाकः सुवीर इति सुवीरः इत्याह यजमान एव वीर्यं दधाति वासिष्ठो सात्यहव्यो देवभागम् सात्यहव्य इति सात्यहव्यः देवभागं पप्रच्छ देवभागमिति देवभागं पप्रच्छ यत् सृञ्जयान् बहुयाजिनो यीयजः बहुयाजिन इति बहुयाजिनः अयीयजो यज्ञं प्रति प्रत्यधिष्ठिवा अधिष्ठिवा
यज्ञपताविति यज्ञपताविति यज्ञपतौ इति सत्यात् सत्याद्वै वै सृञ्जयाः सृञ्जयाः परा बभूवुः बभूवुरिति इतिह होवाच उवाच यज्ञे यज्ञे वाव यज्ञः यज्ञः प्रतिष्ठाप्यः प्रतिष्ठाप्य आसीत् प्रतिष्ठाप्य इति प्रतिष्ठाप्यः आसीत् यजमानस्यापराभावाय अपराभावायेति अपराभावायेत्यपराभावाय इति देवाः देवा गातुविदः गातुविदो गातुविद इति गातुविदः गातुं वित्वा गातुमित इतेति इत्याह आह यज्ञे यज्ञ एव यज्ञं प्रति प्रतिष्ठापयति स्थापयति यजमानस्यापराभावाय अपराभावायेत्यपराभावाय अवभृथयजोगुंषि जुहोति अवभृथयजोगुंषीत्यवभृथ यजोगुंषि जुहोति एवार्वाचीनम् एकहायनादेनः एकहायनादित्येकहायनात् येनः करोति तदेव तैरव अवयजते यजते वः अवभृथमित्यवभृथम् अवैति अप्सु वै अप्सित्यपसु वै वरुणः साक्षादेव साक्षादिति साक्षात् एव वरुणमव अवयजते यजते वर्त्मना वै वा अन्वित्य यज्ञम् अन्वित्येत्यनोविद्य यज्ञगुम् रक्षागुंसि जिघागुंसन्ति साम्ना प्रस्तोतान्ववैति प्रस्तोतेति प्रस्तोता अन्ववैति साम अन्ववैतीत्यनो अवैति साम वै रक्षोहा रक्षोहेति रक्षः रक्षसामपहत्यै त्रिः अपहत्या इत्यपहत्यै निधनमिति निधनम् उपैति एति त्रय इमे लोकाः येभ्य एव लोकेभ्यो रक्षागुंसि रक्षागस्यप अपहन्ति पुरुषः पुरुषो निधनम् पुरुष इति पुरुषः निधनमिति निधनम् उपैति येति पुरुषः पुरुषो हि पुरुष इति पुरुषः हि रक्षस्वी रक्षसामपहत्यै अपहत्या उरुम् अपहत्यादित्यपहत्यै उरुगुम् हि राजा वरुणश्चकार चकारेति इत्याह प्रतिष्ठित्यै
ते राजन् राजन्भिषजः भिषजः सहस्रम् सहस्रमिति इत्याह आह भेषजम् भेषजमेव एवास्मै अस्मै करोति करोत्यभिष्ठितः अभिष्ठितो वरुणस्य अभिष्ठित इत्यभिस्थितः वरुणस्य पाशः पाश इति इत्याह आह वरुणपाशम् वरुणपाशमेव वरुणपाशमिति वरुणपाशम् एवाभि अभितिष्ठति तिष्ठति बर्हिः बर्हिरभि अभिजुहोति जुहोत्याहुतीनाम् आहुतीनाम् प्रतिष्ठित्यै आहुतीनामित्याहुतीनाम् प्रतिष्ठित्याथो प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो अग्निवती अथो इत्यथो अग्निवत्येव अग्निवतीत्यग्निवती एव जुहोति जुहोत्यपबर्हिषः अपबर्हिषः प्रयाजान् अपबर्हिष इत्यपबर्हिषः प्रयाजान् यजति प्रयाजानिति प्रयाजान् यजति प्रजाः प्रजा वै प्रजा इति प्रजाः वै बर्हिः बर्हिः प्रजाः प्रजा एव प्रजा इति प्रजाः एव वरुणपाशात् वरुणपाशान्मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चत्याज्यभागौ आज्यभागौ यजति आज्यभागावित्याज्यभागौ यजति यज्ञस्य यज्ञस्यैव एव चक्षुषी चक्षुषी न चक्षुषी इति चक्षुषी नान्तः अन्तरेति येति वरुणम् वरुणै यजति यजति वरुणपाशात् वरुणपाशादेव वरुणपाशादिति वरुणपाशात् एवैनम् एनम् मुञ्चति मुञ्चत्यग्निवरुणौ अग्निवरुणौ यजति अग्निवरुणावित्यग्निवरुणौ यजति साक्षात् साक्षादेव साक्षादिति साक्षात् एवैनम् एनम् वरुणपाशात् वरुणपाशान्मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चत्यपबर्हिषौ अपबर्हिषावनुयाजौ अपबर्हिषाविद्यपबर्हिषौ अनुयाजौ यजति अनुयाजाविद्यनुयाजौ यजति प्रजाः प्रजा वै प्रजा इति प्रजाः वै बर्हिः बर्हिः प्रजाः प्रजादेव प्रजा इति प्रजाः एव वरुणपाशात् वरुणपाशान्मुञ्चति वरुणपाशादिति वरुणपाशात् मुञ्चति चतुरः चतुरः प्रयाजान् प्रयाजान् यजति प्रयाजानिति प्रयाजान् यजति द्वौ द्वावनुयाजौ अनुयाजौ षट् अनुयाजाविद्यनुयाजौ षट् सम्पद्यन्ते पद्यन्ते षट् षड्वै वा ऋतवः ऋतव ऋतुषु ऋतुष्वेव एव प्रतितिष्ठति तिष्ठत्यवभृथ अवभृथ निचङ्कुण अवभृथेत्यवभृथ निचङ्कुणेति निचङ्कुणेति नीचङ्कुण इत्याह आह यथोदितम् यथोदितमेव यथोदितमिति यथा उदितम् एव वरुणम् वरुणमव अवयजते यजते समुद्रे समुद्रे ते हृदयम् हृदयमप्सु अप्सन्तः अप्सित्यपेषु अन्तरिति इत्याह आह समुद्रे समुद्रे हि ह्यन्तः अन्तर्वरुणः वरुणः सन्त्वा
त्वा विशन्तु विशन्तोषधीः ओषधीरुत उतापः आप इति इत्याह आहाभिः आद्भिरेव आद्भिरित्यतेभिः एवैनम् एनमोषधीभिः ओषधीभिः संयञ्चम् ओषधीभिरित्योषधीभिः संयञ्चम् दधाति दधाति देवीः देवीरापः आप एषः एषवः वो गर्भः गर्भ इति इत्याह आह यथा यजुः यथा यजुरेव यथा यजुरिति यथा यजुः एवैतत् एतत्पशवः पशवो वै सोमः सोमो यत् यद्भिन्दूनाम् भक्षयेत् भक्षयेत् पशुमान् स्यात् पशुमानिति पशुमान् स्यात् वरुणः वरुणस्तु येनम् गृह्णीयात् गृह्णीयाद्यत् यन्न न भक्षयेत् भक्षयेदपशुः अपशुः स्यात् स्यान्न नैनम् एनम् वरुणः वरुणो गृह्णीयात् गृह्णीयादुपस्पृश्यम् उपस्पृश्यमेव उपस्पृश्यमित्युपस्पृश्यम् एव पशुमान् भवति पशुमानिति पशुमान् भवति नैनम् एनम् वरुणः वरुणो गृह्णाति गृह्णाति प्रतियुतः प्रतियुतो वरुणस्य प्रतियुत इति प्रतियुतः वरुणस्य पाशः पाश इति इत्याह आह वरुणपाशात् वरुणपाशादेव वरुणपाशादिति वरुणपाशात् एव निर्मुच्यते मुच्यते प्रतीक्षम् अप्रतीक्षमा अप्रतीक्षमित्यप्रतीक्षम् आयन्ति यन्ति वरुणस्यान्तर्हित्यै अन्तर्हित्यावेधः अन्तर्हित्या इत्यन्तः वेधोऽसि अस्येधिषीमहि येधिषीमहीति इत्याह आह समिधा समिधैव समेधेति समिधा एवाग्निम् अग्निर्नमस्यन्तः नमस्यन्त उपायन्ति उपायन्ति तेजः उपायन्तीत्युपायन्ति तेजोऽसि असि तेजः तेजो मयि मयि धेहि धेहीति इत्याह आह तेजः तेज एवात्मन् आत्मन् धत्ते धत्त इति धत्ते स्फेन वेदिम् वेदिमुद उद्धन्ति हन्ति रथाक्षेण रथाक्षेणवि रथाक्षेणेति रथा अक्षेण विमिमीते विमीते यूपम् यूपम् विनोति विनोति त्रिवृतम् त्रिवृतमेव त्रिवृतमिति त्रिवृतम् एव वज्रम् वज्रकम् संहृत्य संहृत्य भ्रातृव्याय संहृत्येति संहृत्य भ्रातृव्याय प्रहरति हरति स्तृत्यै स्तृत्यै यदन्तर्वेदि अन्तर्वेदि मिनुयात् अन्तर्वेदीत्यन्तः वेदि मिनुयाद्देवलोकम् देवलोकमभि देवलोकमिति देवलोकम् अभिजयेत् जयेद्यत् यद्बहिर्वेदि बहिर्वेदि मनुष्यलोकम् बहिर्वेदीति बहिः वेदि मनुष्यलोकम् वेद्यन्तस्य मनुष्यलोकमिति मनुष्यलोकम् वेद्यन्तस्य सन्धौ वेद्यन्तस्येति वेदि अन्तस्य सन्धौ विनोति सन्धाविति सम्भौ विनोत्युभयोः
उभयोर्लोकयोः लोकयोरभिजित्यै अभिजित्या उपरसंहिता अभिजित्या इत्यभिजित्यैः उपरसंहिताम् मिनुयात् उपरसंहितामित्युपरसंहिताः मिनुयात् पितृलोककामस्य दशनसंहिता पितृलोककामस्येति पितृलोककामस्य रशनसंहिताम् मनुष्यलोककामस्य रशनसंहितामिति रशनसंहिता मनुष्यलोककामस्य च शालसंहिता मनुष्यलोककामस्येति मनुष्यलोककामस्य च शालसंहितामिन्द्रियकामस्य च शालसंहितामिति च शालसंहिताः इन्द्रियकामस्य सर्वान् इन्द्रियकामस्येति इन्द्रियकामस्य सर्वान् समान् प्रतिष्ठाकामस्य ये प्रतिष्ठाकामस्येति प्रतिष्ठाकामस्य ये त्रयो मध्यमास्तान् तान् समान् पशुकामस्यैतान् पशुकामस्येति पशुकामस्य एतान् वै अनुपशवः पशव उपतिष्ठन्ते पशुमानेव पशुमानिति पशुमान् एव भवति व्यतिषजेदितरान् यदिषजेदिति अतिषजेत् इतरान् प्रजयेति प्रजया येनम् पशुभिर्व्यतिषजति पशुभिरिति पशुभिः यतिषजति यम् यतिषजतीति अतिषजति यम् कामयेत प्रमायुकः स्यात् प्रमायुक इति प्रमायुकः स्यादिति इति गर्तमिदम् तस्य गर्तमिदमिति गर्तमिदम् तस्य मिनुयादुत्तरार्ध्यम् वरिष्ठम् उत्तरार्ध्यमित्युत्तरार्ध्यम् वरिष्ठमथ क्रसीयागुंसमेषा वै गर्तमिद्यस्य गर्तमिदिति गर्तमिद् यस्यैवम् मिनोति ताजक् प्रणीयते दक्षिणार्ध्यम् वरिष्ठम् दक्षिणार्ध्यमिति दक्षिणार्ध्यम् वरिष्ठम् मिनुयात् सुवर्गकामस्याथ सुवर्गकामस्येति सुवर्गकामस्य अथ क्रसीयागुंसमाक्रमणमेव आक्रमणमित्याक्रमणम् एव तत्सेतुम् यजमानः कुरुते सुवर्गस्य लोकस्य सुवर्गस्येति सुभागस्य लोकस्य समष्ट्यै यत् समष्ट्यादिदम् अष्ट्यै यदेकस्मिन् यूपे द्वे रशने रशने परिव्ययति रशने इति रशने परिव्ययति तस्मात् परिव्ययतीति परिव्ययति तस्मादेकः एको द्वे जाये विन्दते यत्
नैकाम् एकाकुम् रशनाम् रशनाम् द्वयोः यूपयोः परिव्ययति तस्मात् परिव्ययतीति परिव्ययति तस्मान्न नैका एका द्वौ पती विन्दते पतीति पती विन्दते यम् कामयेत स्त्रियस्य अस्य जायेतेति इत्युपान्ते तस्य उपान्त इत्युपान्ते तस्य व्यतिषजेत् स्त्री यदिषजेदिति अतिषजेत् स्त्रेव अस्य जायते यम् कामयेत पुमानस्य अस्य जायेतेति इत्यान्तम् तस्य आन्तमित्यान्तम् तस्य प्रवेष्टयेत् पुमानेव अस्य जायते असुरा वै देवान् दक्षिणत उपानयन् अनयन्तान् तान् देवा उपशयेनैव उपशयेनेत्युपशयेन एवाप अनुदन्त तदुपशयस्योपशयत्वम् उपशयस्येत्युपशयस्य उपशयत्वं यत् उपशयत्वमित्युपशयत्वम् यद्दक्षिणत उपशयः उपशयरित्युपशयः उपशये भ्रातृव्यापनुद्यै उपशयरित्युपशये भ्रातृव्यापनुद्यै सर्वे भ्रातृव्यापनुत्या इति भ्रातृव्यापनुद्यै सर्वे वै वा अन्ये यूपाः पशुमन्तोऽथ पशुमन्त इति पशुमन्तः अथोपशयः उपशय इत्युपशयः एवा पशुः अपशुस्तस्य यजमानः पशुः पशुर्यत् यन्न न निर्दिशेदार्तिम् निर्दिशेदिति दिशेत् आर्तिमा आर्चेत् ऋच्छेद्यजमानः असौ ते पशुः पशुरिति निर्दिशेत् दिशेद्यम् दृश्याद्यम् यमेव द्वेष्टितम् अस्मै पशुम् दिशति यदि न दृश्यादाहुः आहुस्ते ते पशुः पशुरिति ब्रूयान्न ग्राम्यान् पशून् हिनस्ति नारण्यान् प्रजापतिः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजापति प्रजाः असृजत सः सोऽन्नाद्येन अन्नाद्येनेत्यन्न अद्येन व्यार्ध्यत आर्ध्यत सः स एकादशिनीमपश्यत् तया वै
वैसः सोऽन्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवारुन्ध अरुन्धयत् यद्दश दशयूपाः यूपा भवन्ति भवन्ति दशाक्षरा दशाक्षरा विराट् दशाक्षरेति दशाक्षराः विराडन्नम् विराडिति विराट् अन्नम् विराट् विराट् विराजा विराडिति विराट् विरादैव विराजेति विराजा एवान्नाद्यम् अन्नाद्यमव अन्नाद्यमित्यन्नाद्यम् अवरुन्धे रुन्धे यः ययेकादशः एकादशस्तनः स्तन एवास्यै अस्यै सः स दुहे दुहगेव एवैनाम् येनान्तेन तेन वज्रः वज्रो वै वा एषा येषायम् सम्मीयते मीयते यत् यदेकादशिनी एकादशिनी सा सेश्वरा ईश्वरा पुरस्तात् पुरस्तात् प्रत्यञ्चम् प्रत्यञ्चम् यज्ञम् यज्ञकम् सम्मर्दितोः सम्मर्दितोर्यत् सम्मर्दितोरिति सम्मर्दितोः यत्पात्नीवतम् पात्नीवतम् विनोति पात्नीवतमिति पात्नीवतम् विनोति यज्ञस्य यज्ञस्य प्रति प्रत्युत्तब्ध्यै उत्तब्ध्यै सयत्वाय उत्तब्ध्यायित्युत्तब्ध्यै सयत्वायेति सयत्वाय प्रजापतिः प्रजाः प्रजापतिरिति प्रजापतिः प्रजा असृजत प्रजा इति प्रजाः असृजत सः स रिरिचानः रिरिचानो मन्यत अमन्यत सः स एकादशिनीमपश्यत् अपश्यत्तया तया वै सः स आयुः आयुरिन्द्रियम् इन्द्रियम् वीर्यम् वीर्यमात्मन् आत्मन्नधत्त अधत्त ततः ततो प्रजा इति प्रजाः इव खलु खलु वै वा एषः येष सृजते सृजते यः यो यजते यजते सः स एतरिः रिरिचानः रिरिचान इव यत् यदेषा येषैकादशिनी एकादशिनी भवति भवत्यायुः आयुरेव एव तया तयेन्द्रियम् इन्द्रियम् वीर्यम् वीर्यम् यजमानः यजमान आत्मन् आत्मन् धत्ते धत्ते प्रैव एवाग्नेयेन आग्नेयेन वापयति वापयति मिथुनम् मिथुनकम् सारस्वत्या सारस्वत्या करोति करोति रेतः रेतः सौम्येन सौम्येन दधाति दधाति प्रजनयति जनयति पौष्णेन पौष्णेन बार्हस्पत्यः बार्हस्पत्यो भवति भवति ब्रह्म ब्रह्म वै देवानाम् देवानाम् बृहस्पतिः बृहस्पतिर्ब्रह्मणा ब्रह्मणैव एवास्मै अस्मै प्रजाः प्रजाः प्रजायिति प्रजाः प्रजनयति जनयति वैश्वदेवः वैश्वदेवो भवति वैश्वदेव इति वैश्वदेवः भवति वैश्वदेव्यः वैश्वदेव्यो
वैश्वदेव्य इति वैश्वदेव्यः वै प्रजाः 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 प्रजादिति प्रजाः प्रजा एव प्रजादिति प्रजाः एवास्मै अस्मै प्रजनयति जनयतीन्द्रियम् इन्द्रियमेव एवैन्द्रेण ऐन्द्रेणाव अवरुन्धे रुन्धे विषम् विषम् मारुतेन मारुतेनौजः ओजो बलम् बलमैन्द्राग्नेन ऐन्द्राग्नेन प्रसवाय ऐन्द्राग्नेनेत्यैन्द्र अग्नेन प्रसवाय सावित्रः प्रसवायेति प्रसवाय सावित्रो निर्वरुणत्वाय निर्वरुणत्वाय वारुणः निर्वरुणत्वायेति निर्वरुणत्वाय वारुणो मध्यतः मध्यत ऐन्द्रम् ऐन्द्रमा आलभते लभते मध्यतः मध्यत एव एवेन्द्रियम् इन्द्रियम् यजमाने यजमाने दधाति दधाति पुरस्तात् पुरस्तादैन्द्रस्य ऐन्द्रस्य वैश्वदेवम् वैश्वदेवमा वैश्वदेवमिति वैश्वदेवम् आलभते लभते वैश्वदेवम् वैश्वदेवम् वै वैश्वदेवमिति वैश्वदेवम् वा अन्नम् अन्नमन्नम् अन्नमेव देव पुरस्तात् पुरस्तात् धत्ते धत्ते तस्मात् तस्मात् पुरस्तात् पुरस्तादन्नम् अन्नमद्यते अद्यत ऐन्द्रम् ऐन्द्रमालभ्य आलभ्य मारुतम् आलभ्येत्यालभ्य मारुतमा आलभते लभते विटे विड्वै वै मरुतः मरुतो विषम् विषमेव एवास्मै अस्मानो अनुबध्नाति बध्नाति यदि यदि कामयेत कामयेत यः योऽवगतः अवगतः सः अवगत इत्यवगतः सोप अपरुध्यताम् रुध्यताम् यः योपरुद्धः अपरुद्धः सः अपरुद्ध इत्यपरुद्धः सोम अवगच्छतु गच्छत्विति इत्यैन्द्रस्य ऐन्द्रस्य लोके लोके वारुणम् वारुणमा आलभेत लभेत वारुणस्य वारुणस्य लोके लोक ऐन्द्रम् ऐन्द्रम् यः य एवावगतः अवगतः सः अवगत इत्यवगतः सोप अपरुध्यते रुध्यते यः योपरुद्धः अपरुद्धः सः अपरुद्ध इत्यपरुद्धः सोप अवगच्छति गच्छति यदि यदि कामयेत कामयेत प्रजाः प्रजा मुह्येयुः प्रजादिति प्रजाः मुह्येयुरिति इति पशून् पशून् व्यतिषदेत् व्यतिषदेत् प्रजाः व्यतिषदेदिति वि अधिषदेत् प्रजादेव प्रजादिति प्रजाः एव मोहयति मोहयति यत् यदभिवाहतः अभिवाहतो माम् अभिवाहत इत्यभिवाहतः अपां वारुणम् वारुणमालभेत आलभेत प्रजाः आलभेतेत्यालभेत प्रजावरुणः प्रजा इति प्रजाः वरुणो गृह्णीयात् गृह्णीयात् दक्षिणतः दक्षिणत उदञ्चम् उदञ्चमा आलभते लभते पवाहतः
अपवाहतोपाम् अपवाहत इत्यपवाहतः अपां प्रजानाम् प्रजानामवरुणग्राहाय प्रजानामिति प्रजानाम् अवरुणग्राहायेत्यवरुणग्राहाय इन्द्रः पत्न्या मनुमयाजयते अयाजयत्ताम् ताम् पर्यग्निकृतामुद् पर्यग्निकृतामिति पर्यग्निकृताः उदसृजते असृजत्तया तया मनुः आर्थोद्यते यत्पर्यग्निकृतम् पात्नीभतम् पर्यग्निकृतमिति पर्यग्निकृतम् पात्नीभतमुत्सृजति पात्नीभतमिति पात्नीभतम् उत्सृजति याम् उत्सृजतीत्युते सृजति यामेव एव मनुः मनुर्वृद्धिम् आर्थोत्ताम् तामेव एव यजमानः यजमानरुद्धोति यज्ञस्य वै वा अप्रतिष्ठिताद्यज्ञः अप्रतिष्ठितादित्यप्रतिष्ठितात् यज्ञः परा भवति यज्ञम् परा भवन्तम् यजमानः परा भवन्तमिति परा भवन्तम् यजमानो नो अनुपरा परा भवति यत् यदाज्येन पात्नीभतमुत्सर्गस्थापयति पात्नीभतमिति पात्नीभतम् सर्गस्थापयति यज्ञस्य सर्गस्थापयतीति संस्थापयति यज्ञस्य प्रतिष्ठित्यै यज्ञम् प्रतिष्ठित्यै यज्ञम् प्रतिष्ठन्तम् यजमानः प्रतिष्ठन्तमिति प्रतिष्ठन्तम् यजमानो नो प्रतिष्ठति इष्टम् वपया भवत्यनिष्टम् अनिष्टम् वशयाथ अथ पात्नीवतेनेति पात्नीवतेन प्रचरति तीर्थे एव प्रचरति चरत्यथो अथो एतर्हि अथो इत्यथो एवास्य यामः यामस्त्वाष्ट्रः त्वाष्ट्रो भवति त्वष्टा वै रेतसः सिक्तस्य रूपाणि विकरोति तमेव वृषाणम् पत्नीष्वपि सृजति सः अस्मै रूपाणि विकरोति करोति वा एष इत्याहुः यो राजसूयेन यजत इति यदा वा एष एतेन द्विरात्रेण यजते अथ प्रतिष्ठा अथ संवत्सरमाप्नोति यावन्ति संवत्सरस्याहोरात्राणि तावती रेतस्य स्तोत्रीयाः अहोरात्रेष्वेव प्रतिष्ठति अग्निष्टोमः पूर्वमहर्भवति अधिरात्र उत्तरम्
नानीवाहोरात्रयोः प्रतिष्ठति पौर्णमास्याम् पूर्वमहर्भवति यष्टकायामुत्तरम् नानैवार्धमासयोः प्रतिष्ठति अमावास्यायाम् पूर्वमहर्भवति उत्तृष्टमुत्तरम् नानैव मासयोः प्रतिष्ठति अथो खलु ये एव समानपक्षे पुण्याहे स्यादा तयोः कार्यम् प्रतिष्ठित्यै अपशव्यो द्विरात्र इत्याहुः देह्येते छन्दसि गायत्रम् च त्रैष्टुभम् च जगतीमन्तर्यन्ति न तेन जगति कृतेत्याहुः यदेताम् तृतीयसवने कुर्वन्तीति यदा वा एषा हीनस्याहर्भजते साह्नस्य वासवनम् अथैव जगति कृता अथपशव्यः व्यष्टिर्वा एष द्विरात्रः य एवम् विद्वान् द्विरात्रेण यजते एवास्मा उच्छति अथोतम एवापहते अग्निष्टोममन्तत आहरति अग्निः सर्वा देवताः देवतास्येव प्रतिष्ठति अग्निर्मूर्धादिवः ककुते पतिः पृथिव्या अयम् अपागुम् रेतागुंसि जिन्वति भुवो यज्ञस्य रजसश्च नेता यत्र निजुद्भिः सजसे शिवाभिः दिमूर्धानन्दधिषेषु वर्षा जिह्वामग्ने च कृषे हव्यवाहम् प्रजापतेन त्वदेतान्यन्यः विश्वादातानि परिता बभूव यत्कामास्ते दुहुमस्तन्नोऽस्तु वयग्स्यामपदयोरयीणाम् सवेदपुत्रः पितरगम् समातरम् स सोऽनर्भुवत् स भुवत्वनर्मखः सद्यामूर्णोदन्तरिक्षगुम् स शुभः स विश्वाभुवो अभवत् स आभवत् अग्नीशोमा स वेदसा सहोदीवनतङ्गिरः सन्देवत्रा बभूवधुः युवमेतानि दिविरोचनानि अग्निश्च सोमसक्रतू अधत्तम् युवगुम् सिन्धूगुम् रभिषस्तेरवद्यात् अग्निशोमावमुञ्चतम् गृभीतान् इन्द्राग्निरोचनादिवः परिवादेषु भूषधः तद्वाञ्चेति प्रवीर्यम् स्न्यभद्रमुदसनोति वाचम् इन्द्रायो अग्निसहुरी सपर्यात् यक्ष्यन्तामसव्यस्य भूरेः सहस्रमासहसा वाजयन्ता येन्द्रसानसिकुम् रयिम् सजित्वा नकुम् सदासहम् परिशिष्ठमूतये भर प्रससाहिषे पुरुहूतशत्रून् ज्येष्ठस्ते शुष्मदिहरातिरस्तु इन्द्राभरदक्षिणे नामसूना पतिः सिन्धो नामसि रेवतीना महागुम् इन्द्रो यवोजसा पर्जन्यो वृष्टिमागुम् इव स्तोमे वत्सस्य वावृधे
महागम् इन्द्रो नृपदाचर्षणिप्राः उत द्विवर्हा अमिनः सहोभिः अस्मद्वियक्वा वृधे वीर्याय उरुः पृथुः सुकृतः कर्तृभिर्भूत् पिप्रीहि देवागम् उशतो जविष्ठ विद्वागम् ऋतोगम् ऋतुपते यजेह ये दैव्या ऋत्विजस्तेभिरग्ने त्वगम् होतॄणामस्याय ज्येष्ठः अग्निग्रस्विष्टकृतम् अयाडग्निरग्नेः प्रियाधामानि अयात् सोमस्य प्रियाधामानि अयाडग्नेः प्रियाधामानि अयात् प्रजापतेः प्रियाधामानि अयाडग्नि सोमयोः प्रियाधामानि अयाडिन्द्राग्नियोः प्रियाधामानि अयाडिन्द्रस्य प्रियाधामानि अयान्महेन्द्रस्य प्रियाधामानि अयाद्देवानामाश्यपानाम् प्रियाधामानि यक्षदग्नेर्होतः प्रियाधामानि यक्षस्वम् महिमानम् आयजतामेज्यायिषः कृणोतु सो अध्वराजातवेदाः युषरागम् हविः अग्ने यदद्य विशो अध्वरस्य होतः पावकशो देवेष्वगम् हि यज्वा ऋताय दासि महिना वियद्भोः हव्यावहयविष्ठयारे अद्य श्रियकान्ताय कल्याणनिधये निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हरिः Oh